जय श्री कुलदेवता। जब जीवन में बार बार कष्ट आए, जब 7.5 और ढैया चैन छीन ले, तो शरण लें शनि देव की। यह है शनि पीड़ा शांति स्तोत्रम 11 दिव्य पाठ, जो शनिदेव की कृपा से हर संकट पीड़ा को शांति में बदल देंगे। श्रद्धा से सुने और अनुभव करें दिव्यता अपने जीवन में। श्री शनि पीड़ा शांति स्तोत्रम। नीलमणि प्रभयाकाशं दण्डहस्तं महाबलं पीड़ां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। 7.5 समुत्पन्नां दुःखवृष्टिं विनाशय भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेकसन्तुष्ट नीलजपाकृतिप्रिया नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो। वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम। अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये सर्वपीड़ा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादिव्यं शनिपीडाहरं परं सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। नीलमणिप्रभयाकाशं दण्डहस्तं महाबलं पीडां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। 7.5 समुत्पन्नां दुःखवृष्टिं विनाशय भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेकसन्तुष्ट नीलजपाकृतिप्रिया नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो। वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम। अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये सर्वपीड़ा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादेव्यं शनिपीडाहरं परं सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। नीलमणिप्रभयाकाशं दण्डहस्तं महाबलं पीडां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। साढेसात्यां समुत्पन्नां दुःखवृष्टिं विनाशय भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेकसन्तुष्ट नीलजपाकृतिप्रिया नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो। वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये सर्वपीडा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादिव्यं शनिपीडाहरं परं सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। नीलमणिप्रभयाकाशं दण्डहस्तं महाबलं पीडां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। साढेसात्यां समुत्पन्नां दुःखवृष्टिं विनाशय भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेकसन्तुष्ट नीलजपाकृतिप्रिया नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो। वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये सर्वपीडा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादिव्यं शनिपीडाहरं परं सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। नीलमणिप्रभयाकाशं दण्डहस्तं महाबलं पीडां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। साढेसात्यां समुत्पन्नां दुःखवृष्टिं विनाशय। भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेकसन्तुष्ट नीलजपाकृतिप्रिया नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो। वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम। अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय। क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये। सर्वपीडा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं। तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादिव्यं शनिपीडाहरं परं। सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। नीलमणिप्रभयाकाशं दण्डहस्तं महाबलं। पीडां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। साढेसात्यां समुत्पन्नां दुःखवृष्टिं विनाशय। भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेकसन्तुष्ट नीलजपाकृतिप्रिया नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो। वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम। अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय। क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये। सर्वपीडा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं। तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादिव्यं शनिपीडाहरं परं। सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। नीलमणिप्रभयाकाशं दण्डहस्तं महाबलं। पीडां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। साढेसात्यां समुत्पन्नां दुःखवृष्टिं विनाशय। भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं। पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेक सन्तुष्ट नीलजपाकृते प्रिया। नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय। न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो। वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम। अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय। क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये। सर्वपीडा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं। तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादिव्यं शनिपीडाहरं परं। सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। नीलमणिप्रभयाकाशं दण्डहस्तं महाबलं। पीडां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। साढेसात्यां समुत्पन्नां दुःखवृष्टिं विनाशय। भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं। क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं। पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेकसन्तुष्ट नीलजपाकृते प्रिया। नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय। न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो। वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम। अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय। क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये। सर्वपीडा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं। तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादिव्यं शनिपीडाहरं परं। सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। नीलमणिप्रभयाकाशं दण्डहस्तं महाबलं। पीडां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। साढेसात्यां समुत्पन्नां दुःखवृष्टिं विनाशय। भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं। क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं। पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेकसन्तुष्ट नीलजपाकृते प्रिया। नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय। न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम। अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय। क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये। सर्वपीडा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं। तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादिव्यं शनिपीडाहरं परं। सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। नीलमणिप्रभयाकाशं दण्डहस्तं महाबलं। पीडां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। साढेसात्यां समुत्पन्नां दुःखवृष्टिं विनाशय। भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं। क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं। पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेकसन्तुष्ट नीलजपाकृते प्रिया। नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय। न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम। अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय। क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये। सर्वपीडा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं। तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादिव्यं शनिपीडाहरं परं। सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। नीलमणिप्रभयाकाशं दण्डहस्तं महाबलं। पीडां हर्तुं शनिं वन्दे शान्तिदं कर्म संयुतं। साढेसात्यां समुत्पन्नां दुःखवृष्टिं विनाशय। भक्तानां हितदायिनत्वं नमस्ते कालनायक। ढय्यान्ते च यद् कष्टं ग्रहदोषसमुद्भवं। क्षिप्रं शान्तिं प्रदातु त्वं दयालो लोकपूजिता। शमय शत्रुचिन्तां मे रोगदुःखं च दारुणं। पुरे पुरे च पातासि भक्तपालन ततो महान्। तैलाभिषेकसन्तुष्ट नीलजपाकृते प्रिया। नवग्रहाधिपभूषन्त्रे मम दैन्यं निराकुरु। जातकदोषसम्भूतं विघ्नजालं विमर्दय। न्यायदृष्ट्या फलप्रद धर्मसंस्थापक प्रभो वक्रगत्यां न मां त्याक्षीः चरणं ते शरणं मम। अन्यथा नाशकः कश्चित् दीनबन्धो दयानिधे। अल्पायुषः प्रसादेन दीर्घजीवनम् अर्पय। क्लेशान् प्रत्यहम् उन्मूल्य सौख्यसिन्धो प्रयच्छ मां। भक्तिभावसमायुक्तः पठे स्तोत्रं तव प्रिये। सर्वपीडा प्रणश्यन्ति लभते शान्तिमुत्तमां। दानधर्मरतः सत्त्वे जपे नाम त्वदीयकं। तेन पापं विनश्येत पुण्यवृद्धिश्च जायते। इति स्तोत्रं महादिव्यं शनिपीडाहरं परं। सम्पठ्य यः शमं याति तस्य सौख्यं निरन्तरं। श्रीशनिपीडाशान्तिस्तोत्रं श्रीशनिदेवार्पणमस्तु।